श्रीमद् वाल्मीकि रामायणं सुंदरकांडं एकादशः सर्गः मंदोदर्यां जातां सीतात्वं बुद्धिं युक्तिपर्यालोचनेन निवर्तयन् हनुमान् पानभूमिगतं रावणं परितः प्रसुप्ता नानावस्थाः स्त्रियो अनेकविध पानपात्रादिकं चावालोकयत् परदार दर्शन जन्य दुरितं विशंख्य वशीकृत मनस्कत्वात् संसर्गं निराकुर्वन् तत्रालब्ध अलब्ध सीता शुद्धिर् अन्यत्रान्वेषणं चोपक्रमते अवधूय च तां बुद्धिं बभूवावस्थितस्तता जगाम चापरां चिन्तां सीतां प्रति महाकपिः नरामेण वियुक्ता सा स्वप्तुमर्हसि भामिनी न भोक्तुं नाप्यलङ्कृत् कर्तुं न पानमुपसेवितुं नान्यं तरमुपस्थातुं सुराणामपि चैश्वरं नान्यं नरमुपस्थातुं सुराणामपि चेश्वरं न हि राम समस् कश्चिद् विद्यते त्रिदशेष्वपि अन्येयमिति निश्चित्य भूयस्तत्र च चारसः पानभूमौ हरिश्रेष्ठः सीता सन्दर्शनोत्सुकः कीडितेनापराह्ला क्लान्या गीतेन च तथापराः नृत्येन चापराः क्लान्ताः पानविप्रहतास्तथा मुरजेषु मृदङ्गेषु चेलिकासु च संस्थिताः तथा अस्तरणमुख्येषु संविष्टाश्चापराः स्त्रियः अङ्गनानां सहस्रेण भूषितेन विभूषणैः रूपसल्लापशीलेन युक्तगीतार्थभाषिणां देशकालाभियुक्तेन युक्तवाक्याभिधामिदायिना रथादिकेन संयुक्तां ददर्श हरियूतपः अन्यत्रापि वरस्त्रीणां रूपसल्लापशायिनां सहस्रं युवतीनां तु प्रसुप्तं न स ददर्शः देशकालभियुक्तं तु युक्तवाक्याभिधायितत् रथाविरतसंसुप्तं ददर्श हरियूतपः तासां मध्ये महाबाहुः शुशुभे राक्षसेश्वरः गोष्ठे महति मुख्यानां गवां मध्ये यथा वृषभः स राक्षसेन्द्रः शुशुभे ताभिः परिवृतः स्वयं करेणुभिर्यतारण्ये परिकीर्णो महाद्वीपः सर्वकामैरुपेतां च पानभूमिं महात्मनः ददर्श कपिशार्दूलस्तस्य रक्षः पतेर्गृहे मृगाणां महिषाणां च वराहाणां च भागशः तत्र नेयस्तानि मांसानि पानभूमौ ददर्श सः रौक्मेषु च विशालेषु वाजनेष्वप्यभाषितान् ददर्श कपिशार्दूलो मयूरान् कुक्कुटांस्तथा वराहवग्रीनसखान् सखान् दधि सौवर्चलायुतान् शल्यान् मृगमयूरांश हनुमानन्ववे वैक्षत कृकलान् विविधान् छागान् चषकानधर्म नर्ध भक्षितान् महिषानेकशल्यांश्च छेदांश कृतनिष्ठितान् लेह्यानुच्छावचान्ये पेयान् भोज्यान् युच्छवचानि च तथां लवणोत्त सौर्वि विविधैरागकाण्डवैः
महानूपुरकेयूरै आपविद्धैर् महाधनैः पानभाजन विक्षिप्तैः फलैश्च विविधैरपि कृतपुष्पोपहारा भूरधिकां पुष्यति क्षियं तत्र तत्र च विन्यस्तैः सुश्लिष्ट शयनासनैः पानभूमिर्विना वह्निं प्रदीप्तेवोपलक्ष्यते बहुप्रकारै विविधैर्वरसंस्कार संस्कृतैः मांसै कुशल संयुक्तैः पानभूमिगतैः पृथक् दिव्याः प्रसन्ना विविधाः सुराकृतसुरा अपि शर्करासव माध्विकाः पुष्पासवक फलासवाः वासचूर्णश्च चूर्णैश्च विविधैः मृष्टास्तैस्तैः पृथक् पृथक् सन्तता शुशुभे भूमिर्माल्यैश्च बहुसंस्थितैः हिरण्मयैश्च कलशैर्भाजनैः स्फटिकैरपि जाम्बूनदमयैश्चान्यैः करकैरपि संवृता राजतेषु च कुम्भेषु जाम्बूनदमयेषु च पानश्रेष्ठां यथा तथा भूमिं कपिस्तत्र ददर्श सोपश्यच्छात कुम्भानि सीदोर्मणि मयानि च तानि तानि च पूर्णानि भाजनानि महाकपिः क्वचिद्दर्धा वशेषानि क्वचित् पीतान् यशेषतः क्वचिन्नेव प्रपीतानि पानानि स ददर्शः क्वचित् भक्ष्यांश विविधान् क्वचित् पानं विभागतः क्वचिद् दर्धावशेषानि पश्यन् वै विचचारः शयनान्यत्र नारीणां शून्यानि बहुधा पुनः परस्परं समाश्लिष्य काचित् सुप्ता वराङ्गनाः काचिच्च वस्त्रमन्यस्य अपहृत्योपगृह्य च उपगम्या बला सुप्ता निद्रा बलपराजिता तासामुच्छ्वासमवातेन वस्त्रं माल्यं च गात्रजं नात्यर्थं स्पन्दने चित्रं प्राप्य मन्दविमानिलं वचन्दनस्य च शीतस्य सीदोर्मधुरसस्य च विविधस्य च माल्यस्य पुष्पस्य विविधस्य च बहुधा मारुतस्तस्य गन्धं विविधं मुद्वहन् स्नानानां चन्दनानां च धूपानां चैव मूर्छितः प्रभवौ सुरभिर्गन्धो विमाने पुष्पके तदा श्यामावदातास्तत्र तत्राण्याः काश्चित् कृष्णवराङ्गणाः काश्चित् काञ्चनवर्णाङ्ग्यः प्रमदा राक्षसालये तासां निद्रावशत्वाच्च मदनेन विमूर्छितं पद्मिनीनां प्रसुप्तानां रूपमासीद्य तैव हि अतैव हि एवं सर्वमशेषेण रावणान्तःपुरं कपिः ददर्श स महातेज न ददर्श न च जानकी निरीक्षमानश्च ततस्ता स्त्रियः स महाकपिः जगाम महतीं शङ्कां धर्मसाध्वस शङ्कितः परदारावरोधस्य प्रसुप्तस्य निरीक्षणम् इदं खलु ममात्यर्थं धर्मलोपं करिष्यति नहि मे परदाराणां दृष्टिर्विषय वर्तिनि अयं छात्र मया दृष्टः परदारपरिग्रहः तस्य प्रादुर्भूत् चिन्ता पुनरन्या मनस्विनः निश्चितैकान्तचित्तस्य कार्यनिश्चयदर्शिनी
कामं दृष्ट्वा मया सर्वा विश्वस्ता रावण स्त्रियः न तु मे मनसा किञ्चित् आवैकृत्यमुपपद्यते मनो हि हेतुः सर्वे पापे पापमिन्द्रियाणां प्रवर्तने शुभाशुभावस्थासु तच्च मे सुव्यवस्थितम् सुव्यवस्थितं नान्यत्र हि मया शक्या वैदेहि परिमार्गितुं स्त्रिया हि स्त्रीषु दृश्यन्ते सदा संपरिमार्गणे यस्य सत्त्वस्य योनिस्तस्यां तत्परिमार्गते न शक्यं प्रमदा नष्टा मृगीषु परिमार्गितुं तदितं मार्गितं तावच् क्षुद्धेन मनसा मया रावणान्तःपुरं सर्वं दृश्यते न च जानकी देवगन्धर्वकन्याश्च नागकन्याश्च वीर्यवान् अवेक्षमाणो हनुमान् ऐवापश्यत जानकीं राम ताम पश्यन् कपिस्तत्र पश्यन् शान्यावरस्त्रियः अपक्रम्य तदा वीरः प्रस्तातुमुपचक्रमे सभूय सर्वत श्रीमान् मारुतिर्यत्नमाश्रितः आपान भूमिमुत्सृज्य तां विचेतुं प्रचक्रमे इत्यार्थे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे एकादशः सर्गः।